महान्तं वरेण्यं जगन्मङ्गलं तं सुधारम्यगात्रं हरं नीलकण्ठं सदा गीतसर्वेश्वरं चारुनेत्रं भजे शङ्करं साधुचित्ते वसन्तं भुजङ्गं ददानं गले पञ्चवक्त्रं जटास्वर्णदि युक्तमापात्सुनाथम् अबन्धोः सुबन्धुं कृपाक्तिर्न दृष्टिं भजे शङ्करं साधुचित्ते वसन्तं विभुं सर्वविख्यातमाचारवन्तं प्रभुं कामभस्मीकरं विश्वरूपं पवित्रं स्वयंभूतमादित्यतुल्यं भजे शङ्करं साधुचित्ते वसन्तं स्वयं श्रेष्ठमव्यक्तमाकाशशून्यं कपालस्रजं तं धनुर्बाणहस्तं प्रशस्तस्वभावं प्रमारूपमाद्यं भजे शङ्करं साधुचित्ते वसन्तं जयानन्ददं पञ्चधामोक्षदानं सरञ्चन्द्रचूडं जटाजूटमुग्रं लसच्चन्दनालोपिताङ्ग्रद्विदयं तं भजे शङ्करं साधुचित्ते वसन्तं जगद्व्यापिनं पापजीमूतवज्रं परं नन्दिपूज्यं वृषारूढमेकं परं सर्वदेशस्य मात्मस्वरूपं भजे शङ्करं साधुचित्ते वसन्तम्।